वाहते नदीश्वरी पवित्ररे नागमोडे शोभितो तो कंठी नामोणिशोभितो कण्ठिसर्पमित्ररे गर्ज तो शुभं शिवं नमोऽस्तु ते शिवत्वताण्डवं नमो तरङ्गरङ्गहर्षमोदजाह्नवीति शोभती लटा जटावटातुरी कपालिति विराजति तु अग्निमस्तकी जसाललाति सूर्यशोभतो तु मारे मातित्या प्रकाशितो समावितो जगज्जगत्तिप्राणिमात्रान्तरे पार्वती पार्वतीसमान्तरे अनुग्रही दयाघना तु सर्वव्यापि लोचना त्रिलोकि चाचराचरा च दिव्यलोक आत्मना भुजङ्गवासुकी च याभूषणमणिप्रदीप्ततो दहादिशाञ्च या देवीं देवीञ्चे भुखप्रभेणे उजळितो गजेन्द्रचीरचर्म अङ्गवस्त्रशङ्करा नमो मनः मनात् शान्ति देतु जीवजन्तु रक्षितो बटादिसे प्रदानकर्तुसम्पदामुकूटिचन्द्रमावसे केशलालनागहारबाञुनीभटादिसे आयदानत्याफलाञ्च केशराणि रङ्गता परागनिर्मिति कपाली इन्द्रविष्णुदेवता कुन्तले देतु सिद्धि कलापकेशदेतुसिद्धिनैतिकी कामदेववस्मोयद्विकुण्डमस्तकी देवलोकवासि तु अधिपति तु स्वामि रे मयङ्कबालशोभतो तु सुन्तर्यामि रे त्रिनेत्रधारणी तु शम्भुनाथमनरमणसा रूपबालकामदेवाग्निविनाशोत्तसाथगतगत्कपालितो ज्वालमुखी नाचतो चित्रकार उच्चशिल्पत्यागमे त्रिकोरतो त्रिभुवनि भारवाहे वैभवाची कृपा मन्दकिनी जटधारी भाळिपुञ्ज चाङ्गति गजचरमि साजल्या मेघकाले काळेदयस्य सावल्या शिरोधरा बाहुमूल ब्रह्मव्यापि अन्तरा नीलपद्मोमले जयस्य कण्ठिसादबावतिपति बलि च नाश त्रिपुर अन्धकविनाश विनाश कोडुनी भूलोकपाश ॐ नमः ॐ नमो नमः शिवाय भमरवलय शोभते मधुसुगन्धशमकदम्बसुमधूरडोलते कामदेव बले हस्तत्रिपुरन्दकी समस्त यमकिनाश डिमिड डिमिडिमिडिमिडोल जयसे वाजति ताण्डवे नर्तनकरीत पद उमेश नाचति अग्निशिखा नृत्यमाथि नागश्वास सोडति गरिमामय नमन भक्ति सुक्ति करिता समभाव दृष्टि राखे दृष्टिराख्य राजरङ्गकता तृणाङ्कुरे कुमोदिनी समानमित्रशत्रुता रत्नधूलव्यालहार समवृत्तिमान्यता त्यागदोषदुर्गुणासि अश्रुपूर्णनयनिजो भागिरथी वाटिकेत वासकरुनिरागतोचित्तपाव हातडोयि जोडुनि शर्वमन्त्रजापकर सुखयैलुनि देवाङ्गनाञ्जिया बटात् पुष्पहारकेशरी सुगन्धमय परागकणकरि शिवाङ्ग कस्तूरियङ्ककान्तिसादरी उमापति चान्तरि प्रमोद हर्षदेवरा प्रसन्नता महेश्वरी पाप नष्ट कर महान अष्ट पापनकानष्टिनी तु देवी अष्ट तो कामिनी शिव विवाह गान श्रेष्ठ के जगी परम महेश नष्ट नमो शिवं तवन करित उग्रस्त्र होती शुद्ध भावे स्मरण नित्य व्यक्त होते जावरे। विरुद्ध निड़े गतिश्रद्धावंत सातहो भ्रमुक्त मोहमुक्त चेतनाथनाथ हो प्रदोषकालगोतसा सम्पन्नकर उपासना गातपात नित्यकाव्यरचित जय दशानना रथघोडाहत्तियुक्त अचल ऐश्वर्यमिळे शिवताण्डवस्तोत्रगातलक्ष्मीहरिफुले ॐ नमः शिवा ॐ नमः पतये